We begin a recital with a Pushpanjali. Pushpanjali is a Sanskrit word where Pushpa means flower and Anjali means an offering. It's a salutation to Lord Nataraja, the Guru, the musicians, and the audience. It's an invocatory piece done at the beginning of the recital. This music is composed and tuned by Sri M. S. Sukhi, and we are really very happy to have him on Natvangam for today's performance on Mridangam. This Pushpanjali is set in Ragam Jog and Talam Adi, followed by Vinayaka Stuti, set in Ragam Arabhi and Adi Talam. तां धीं जुनुदगधीं धीं तद्धीं तां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं तद्धीं तत्तकद्धीं तज्जुनुधीं तत्तां तगिटतगतां धीं जुनुदगधीं धीं तद्धीं
तधिमिकिटतां जुणुत्तद्धीं तधिमिकिटतां ततां तधीं ततों तनं जुणुतगतां धीतां जुणुत्तद्धीं तधिमिकिटतां जुणुत्तद्धीं तधिमिकिटतां ततां तधीं ततों तनं तां धीं तधीं तकिटतगधीं धीं तात्नं तद्धीं तधीं जुणुतां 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 धीं तधीं तकिटतगधीं धीं तात्नं तद्धीं तधीं जुणुतां जुणुतां जुणुतद्धिमिकिटधिनतां तधिकिनतुतं धिद्धिमिकिटधिन्नतां तद्धिङ्गिनतुतं धिमिकिटधिन्नतां तद्धिं तधिगिनतुतां तद्धिद्धिमिकिटधिन्नतां तद्धिं तधिगिनतुतं धिद्धिमिकिटधिन्नतां तद्धिङ्गिनतुतं धिमिकिटधिनतां तधिगिनतुतां तद्धिद्धिमिकिटधिनतां तधिगिनतुतं धिद्धिमिकिटधिन्नतां तद्धिङ्गिनतुतं धिमिकिटधिन्नतां तद्धिं तधिगिनतुतां धीं जुणुदगधीं धीं तद्धीं तद्धीं तत्तकधीं तज्जुणुधीं तत्तां तकिटतगतां धीं जुणुतकधीं धीं तद्धीं जुणुधीं तद्धीं जुणुतकधीं धीं तद्धीं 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 अगजानन पद्मार्कं गजाननमकर्निशम् अगजानन पद्मार्कं गजाननम् अकर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे एकदन्तम् उपास्महे प्रणवाकारं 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 सिद्धिविनायकं प्रसन्न स्मितवदनं प्रसन्न स्मितवदनम् अनुभावये प्रणवाकारं सिद्धिविनायकं प्रसन्न स्मितवदनम् अनुभावये प्रणवाकारं सिद्धिविनायकं प्रसन्न
स्मितवदनम् अनुभावये प्रणवाकारम् गणनायकं निखिलभुवनमङ्गलवरदायकं गणनायकं निखिलभुवनमङ्गलवरदायकं मणिगणकिरणनानाविधकल्पधरणं लोककारणं मणिगणकिरणनानाविधकल्पधरणं लोककारणं मणिगणकिरणनानाविधकल्पधरणं लोककारणं प्रणवाकारं सिद्धिविनायकं प्रसन्न स्मितवदनम् अनुभावये प्रणवाकारम् अभिसंवृत शिवगण सुरगण महतानन्दनटनम् अभिसंवृत शिवगण सुरगण महतानन्दनटनम् अभिसंवृत शिवगण सुरगण महतानन्दनटनम् अभिसंवृत शिवगण सुरगण महतानन्दनटनम् दुन्दुभिदिन्दिमि मृदङ्गडमरुकरं धिमृत धिमृत समजलचरणं करुणारसवर्षणमुखकमलं कार्त्यायनि बलप्रदनं नन्दकुमारनब्धिवरप्रदम् अतिशयलम्बोदरविकटराजममलं प्रणवाकारम् नन्दकुमारलब्धिवरप्रदमतिशैलम्बोदरविकटराजममलं प्रणवाकारम् सिद्धिविनायकं प्रसन्न स्मितवदनम् अनुभावये प्रणवाकारम् सिद्धिविनायकं प्रसन्न स्मितवदनम् अनुभावये प्रणवाकारम् सिद्धिविनायकं विनायकं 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 Wonderful performance, dancers. It was highly on pace. An arangetram is the moment that every young dancer looks forward to. It's supposed to be the first repertoire they perform on stage and showcase their talent
after years of intense training. Arangetram is always a memorable day that every dancer would cherish throughout her life. And I wish this day turns out to be special for today's three dancers as well.